सम्यक् श्रूयते? आचार्य श्रूयते। प्रारम्भं कुर्मः। श्रीशङ्कराचार्य नवावतारं विश्वेश्वरं विश्वगुरुं प्रणम्य वेदान्तशास्त्रश्रवणालसानां बोधाय कुर्वे कमपि प्रबन्धम्। प्रथमं प्रश्नानां समाधानं वदामि, ततः अनन्तरम् अग्रे निरूपणं करोमि। ह्यः कश्चन प्रश्नः पृष्टः आसीत्, अखण्डार्थत्वं नाम किम् इति। एकः प्रसिद्धः श्लोकः अस्ति, परिभाषादौ पठितः भवति। संसर्ग असंगि सम्यग्धि हेतुता या गिराम् इयम् उक्ताखण्डार्थता यद्वा तत्प्रातिपदिकार्थता इति। गिराम् तत्त्वमस्यादिवाक्यानां संसर्ग अविषयक ज्ञानजनकत्वं वर्तते। भूतले घटः अस्ति इति किञ्चित् वाक्यं, तत्र वाक्येन संसर्गः अपि विषयीक्रियते। भूतलम् अधिकरणम् अस्ति, घटः आधेयः अस्ति, तयोर्मध्ये सम्बन्धः अस्ति। अनेन वाक्येन संसर्ग विशिष्टः शाब्दबोधः जायते। येन वाक्येन संसर्ग अविषयकः केवल प्रातिपदिक मात्र विषयकः शाब्दबोधः जायते तत्त्वमस्यादिवाक्येन, तत् तत्त्वमस्यादिवाक्यम् अखण्डार्थबोधकं वाक्यम् इति कथ्यते। तथा च अखण्डार्थता नाम संसर्ग असंगि ज्ञान जनकत्वम् इति वक्तुं शक्यते। इतः परम् अपरः प्रश्नः पृष्टः आसीत्, तत्र अन्यत् एकम् अत्र योजनीयमस्ति। अखण्डं ब्रह्म इति यदा उच्यते तदानीं तु अखण्डं ब्रह्म इत्यत्र अखण्डम् इति शब्दस्य सजातीय विजातीय स्वगत भेदशून्यम् इति अर्थः। तत्र अपरः अर्थः, अत्र अपरः अर्थः, अतः अत्र संशयः मास्तु। द्वितीयः प्रश्नः आसीत्, सद्यः एव ग्रुप् मध्ये पृष्टः। यदि स्व अध्यासार्थम् अविद्या अज्ञानं स्वमेव अपेक्षते तर्हि आत्माश्रयः दोषः खलु, तत् कथं वार्यते इति प्रश्नः। तस्य समाधानं सुलभमस्ति। यदि अज्ञानाध्यासः साधिः स्यात् तर्हि अवश्यम् उत्पत्तौ आत्माश्रयः भवति, तद् वारयितुं न शक्यते। अतः एव वयम् अज्ञानाध्यासम् अनादिं वदामः। तथा च अज्ञानाध्यासः अनादिः इति कृत्वा उत्पत्तौ आत्माश्रयः आक्षेप्तुं न शक्यते। अन्यत्र तु समाधानं पूर्वमेव जातमस्ति इति प्राक्तनपाठविषये प्रश्नाः, अनन्तरं समाधानम्। इतः परम् अद्यतनपाठस्य अनुवर्तनं कुर्मः। अज्ञानम् इति कश्चन पदार्थः सिद्धः। सः पदार्थः अभावरूपः न, किन्तु अभावभिन्नः भावपदार्थः इति च साधनं कृतमस्ति। इतः परम् अध्यासे सिद्धे सति किं भवति इति अग्रे निरूप्यते। पश्यन्तु, एवं पंक्तिः आरभ्यते, तेन अज्ञानाध्यास विशिष्टे चैतन्ये अहंकाराध्यासः इति। एतस्याः पंक्तेः अवगमात् प्राक् अध्यास विषये किञ्चित् अवगन्तव्यमस्ति, तद् निरूपयामि, ततः अनन्तरं पंक्तियोजनादिकं करोमि। प्रतीति अनुसारेण योग्यता बलाच्च अध्यासः स्वीकर्तव्यः भवति। कः अभिप्रायः? कुत्र किम् आरोपितम् इत्येतत् प्रतीतिम् अनुसृत्य वयम् अवलोकयामः। अनन्तरं योग्यता अस्ति चेदेव कुत्रचित् कस्यचित् अध्यासः भवितुमर्हति। यदि योग्यः सः पदार्थः न,
तर्हि अध्यासः भवितुं नार्हति इति स्थितिः। इदानीं प्रश्नः, कुत्र कस्य अध्यासः जातः इति कथम् अवगन्तव्यम् इति। अस्य समाधानं सुलभम् अस्ति। प्रथमम् अध्यासकालीना प्रतीतिः अवलोकनीया, ततः अनन्तरं बाधकालीना प्रतीतिः अवलोकनीया। इदं रजतम् इति भ्रान्तिकाले कालीनं ज्ञानम्। इदानीं कश्चन शुक्तिकायां रजतं पश्यति, अनुभवति इदं रजतम् इति। किञ्चित् कालानन्तरं समीपं गच्छति, समीपं गत्वा अवगच्छति इदं रजतं न इति। पूर्वं भ्रान्तिकाले या प्रतीतिः आसीत् तां प्रतीतिं पश्यन्तु, तत्र रजतं गृह्यमाणम् अस्ति। इदानीं तावत् रजतं नास्ति इति गृह्यमाणम् अस्ति। तथा च यत् बाधकालीन प्रतीतौ निषिध्यते, प्राक् तु अस्ति इति अवगम्यते, तत् आरोपितम् इति निश्चेतव्यम्। पूर्वम् इदं रजतम् इत्यत्र रजतं गृह्यमाणम् आसीत्, ततः अनन्तरं नेदं रजतम् इति बाधकाले रजतस्य निषेधः क्रियमाणः अस्ति। तथा च रजतम् आरोपितम् इति स्वीकर्तव्यम्। अन्यत्र अपि इदं प्रदर्शयामि। मुखं दर्पणे आरोप्यते, दर्पणे मुखम् अस्ति इति प्रतीतिः जायते। किञ्चित् कालानन्तरं दर्पणं दूरे स्थापयामि, तदानीं दर्पणे मुखं नास्ति इति प्रतीतिः जायते। पूर्वं तु न रजतम्, अत्र रजतं नास्ति अथवा नेदं रजतम् इति प्रतीतिः जायमाना आसीत्। इदानीं तु दर्पणे मुखं नास्ति इति प्रतीतिः जायमाना अस्ति। अतः दर्पणे मुखस्य सम्बन्धः प्राक् अवगम्यमानः आसीत्, ततः अनन्तरं सम्बन्धः निषिध्यमानः अस्ति। अतः किम् आरोप्यते अस्मिन् स्थले इत्युक्ते दर्पणे मुखसम्बन्धः एव आरोप्यते, न तु मुखमेव आरोप्यते। तथा च पूर्वम् अध्यासस्थलं यत् प्रदर्शितम् इदं रजतम् इति स्थलं, तत्र रजतस्य स्वरूपेण अध्यासः, रजतम् एव आरोप्यते, ततः अनन्तरं रजतम् एव निषिध्यते इति स्थितिः। परन्तु द्वितीयस्थलं यद्वर्तते, दर्पणे मुखम् अस्ति, दर्पणे मुखं नास्ति इति स्थलं यद्वर्तते, तत्र दर्पणे मुखस्य एव आरोपः न, किन्तु मुखसम्बन्धमात्रम् आरोप्यते इति निश्चितं भवति। तथा च इदमेव शास्त्रे कथ्यते स्वरूपेण अध्यासः, संसर्गतया अध्यासः इति। रजतं स्वरूपेण इदमि आरोपितम् इति कथ्यते, मुखस्य संसर्गः एव आरोपितः इति च कथ्यते। एवं अध्यासे भेदः अवगन्तव्यः। इदं किमर्थं निरूपितम् आदौ इति पश्चात् वदामि, तदानीम् एव अवगम्यते, परन्तु प्रागेव इदम् अपेक्षितम् आसीत् इति कृत्वा निरूपणं कृतम्। इतः परं ग्रन्थम् अवलोकयन्तः गच्छामः। ग्रन्थे अध्यासस्य क्रमः निरूपितः अस्ति। कथम् अध्यासस्य, कः अध्यासस्य क्रमः इत्युक्ते, प्रथमं अद्वितीये आत्मनि अज्ञानाध्यासः इति निरूपितम्। अज्ञानाध्यासः यत्र वर्तते तत्र अहङ्कारस्य अध्यासो भवति। अहङ्काराध्यासः इत्यनेन अन्तःकरणस्य अध्यासः इति अर्थः विवक्षितः अस्ति। प्रथमम् अन्तःकरणस्य आरोपः भवति इति अभिप्रायः। अन्तःकरणारोपः जातः, ततः अनन्तरं कस्य आरोपः इत्युक्ते अन्तःकरणधर्मस्य आरोपः भवति। अन्तःकरणस्य धर्माः के इति चेत् कामादयः अन्तःकरणस्य धर्माः। नैयायिकाः
कामादयः आत्मनः धर्माः इति कथयन्ति, परन्तु श्रुतिः कामः संकल्पः इत्यादि रूपा मनसि कामादयः धर्माः वर्तन्ते इति कथयति। तथा च वयं श्रुत्यर्थं पर्यालोचयन्तः कामादयः अंतःकरणे एव वर्तन्ते इति स्वीकुर्मः। तान् कामादीन् आत्मनि आरोपयामः। अनुभवः कथम् अस्ति? अहम् इच्छावान् इत्यादि रूपेण अनुभवः अस्ति। अहं सुखी, अहं दुःखी इत्यादि रूपेण च अनुभवः अस्ति। एतावदेव न, इन्द्रियधर्माणां च आरोपः भवति। इन्द्रियधर्माणाम् आरोपः नाम कः इन्द्रियधर्मः इत्युक्ते काणत्वादिकम् इन्द्रियधर्मः। काणत्वं नाम किम् इत्युक्ते चक्षुषः रूपादि अग्राहकत्वम् एव काणत्वम्। तथा च इन्द्रियधर्माः ये काणत्वादयः सन्ति तेषाम् आरोपः अपि भवति। कुत्र? यत्र अंतःकरणस्य अध्यासः जातः आसीत् तत्रैव। इदानीं कश्चन प्रश्नः उत्तिष्ठति। अंतःकरणस्य अध्यासः उक्तः, अहंकारस्य अध्यासः उक्तः, ततः अनन्तरम् अंतःकरणधर्माध्यासः उक्तः। एवमेव प्रथमम् इन्द्रियाध्यासः वक्तव्यः, ततः अनन्तरम् इन्द्रियधर्माणाम् अध्यासः वक्तव्यः खलु। तद्विहाय कथं साक्षात् इन्द्रियधर्माणाम् अध्यासः उच्यते इति पूर्वं क्रमं पश्यन्तु। प्रथमम् अंतःकरणस्य अध्यासः उक्तः, ततः अनन्तरम् एव अंतःकरणधर्माणाम् अध्यासः उक्तः। एवमेव प्रकृते प्रथमम् अंतः सम्यक् श्रूयते खलु? श्रूयते। हाँ, श्रूयते महोदय। अस्तु अस्तु। प्रथमम् इन्द्रियाध्यासः भवेत्, ततः अनन्तरम् इन्द्रियधर्माणाम् अध्यासः भवेत् खलु इति प्रश्नः। अस्य समाधानम् इदमस्ति। अहं चक्षुः, अहं श्रोत्रम् इत्यादि रूपेण अनुभवः अस्माकं नास्ति। किंच यदि इन्द्रियाणाम् अपरोक्षे आत्मनि अध्यासः स्यात् तर्हि इन्द्रियाणाम् अपि अपरोक्षत्वं स्यात्। परन्तु इन्द्रियं परोक्षम् अपरोक्षं न। तथा च इन्द्रियस्य अपरोक्षे धर्मिणि अपरोक्षे आत्मनि अध्यासो नास्ति। एतावानेव अभिप्रायः अस्ति। यस्मिन् अंतःकरणादीनाम् अध्यासः जातः अस्ति तस्मिन्नेव इन्द्रियस्य अध्यासो नास्ति इति। प्रश्नः झटिति उत्तिष्ठति। तर्हि इन्द्रियाध्यासः कुत्र इति। अस्य समाधानं टीकादौ द्रष्टव्यमस्ति। तत्र अनेक प्रकारकं समाधानं वर्तते। शास्त्रे इतोपि बहवः अत्र प्रवेशं प्राप्नुवन्तः सन्ति। अतः सः विषयः टीकास्थः अस्ति, अनन्तरम् ईषत् क्लिष्टः अस्ति इति कृत्वा मया त्यज्यते। ग्रन्थे तु एतावदेव निरूपितमस्ति। अपरोक्षे धर्मिणि अपरोक्षे आत्मनि तु इन्द्रियाणाम् अध्यासो नास्ति। अतः इन्द्रियाध्यासम् अनुक्त्वा एव इन्द्रियधर्माणाम् अध्यासः कथितः। ततः अनन्तरम् इन्द्रिय अध्यासानन्तरं यत्र क्षम्यताम् इन्द्रियधर्माणाम् अनन्तरं मनोधर्माणाम् अध्यासानन्तरम् इदानीम् अध्यस्तः यः अध्यासानन्तरं क्षम्यताम् तद्विशिष्टे आत्मनि दर्शित अध्यास विशिष्टे आत्मनि देहस्य अध्यासो भवति। कः देहः? अयं स्थूलदेहः। अस्य स्थूलदेहस्य अध्यासः। इदानीम् अध्यासः कथम् इति पर्यालोचनीयमस्ति। अहं देहः इत्येवं रूपेण कस्यापि अनुभवो नास्ति। मया पूर्वमेव निरूपितं। प्रतीत्यनुसारम् अध्यासः कः इति वक्तव्यम् इति।
अहं देहः इत्येवं रूपेण कस्यापि अनुभवो नास्ति। कथम अनुभवः अस्ति इत्युक्ते अहं मनुष्यः, अहं गौरः, अहं कृष्णवर्णीयः इत्येवं रूपेण अनुभवः अस्ति। तर्हि अत्र अहं मनुष्यः इति अनुभवे मनुष्यशब्देन कः उच्यते इत्युक्ते मनुष्यशब्देन देहः एव उच्यते। तथा च अहं देहः इति अनुभवः नास्ति, परन्तु अहं मनुष्यः इति अनुभवः अस्ति इति सिद्धम्। अतः अध्यासः अपि एवमेव जायते इति कल्प्यते। कथम अध्यासः जायते इत्युक्ते स्थूलदेहस्य देहत्वेन रूपेण अध्यासः नास्ति। अहं देहः इति अभिमानः अनुभवः नास्ति खलु, देहत्वेन रूपेण देहस्य अध्यासो नास्ति। तर्हि कथम अध्यासः अस्ति इत्युक्ते मनुष्यत्वादि धर्म विशिष्ट रूपेण एव अध्यासः, अथवा मनुष्यत्वादि धर्म पुरस्कारेण एव अध्यासो भवति। तथा च अहं देहः इति अनुभवो न, अहं मनुष्यः इत्येव अनुभवः। अहं मनुष्यः इत्यत्र मनुष्य शब्देन कः विवक्षितः इत्युक्ते शरीर देहः एव विवक्षितः, परन्तु देहस्य देहत्वेन रूपेण आरोपः न, किन्तु मनुष्यत्वादि धर्म पुरस्कारेण आरोपः इति। इतः परं देहस्यापि आरोपः जातः। देहस्य आरोपानन्तरं देहधर्माः अपि आरोप्यन्ते। देहधर्माः के? स्थौल्यादयः देहधर्माः। ते धर्माः अपि आत्मनि आरोप्यन्ते। एतावदेव न, स्थौल्यम् इत्यादिकम् आरोप्य ततः अनन्तरं बाह्यधर्माः अपि आत्मनि आरोप्यन्ते। कथम् इत्युक्ते भार्या पुत्रः इत्यादिषु प्रथमं स्वामित्वम् आरोप्यते। अहं भार्यादीनां स्वामी इति आरोपः क्रियते। ततः अनन्तरं भार्यपुत्रादिषु विकलेषु सकलेषु वा अहमेव विकलः, अहमेव सकलः इत्यादिकम् आरोप्यते। साकल्यं नाम किम् इत्युक्ते विनयादि गुणवत्वं साकल्यं। विनयादयः गुणाः तद्वत्वम् एव साकल्यम्। वैकल्यं नाम किम् इत्युक्ते तदभावः वैकल्यम्। कदाचित् पुत्रः काञ्चित् पदवीं प्राप्नोति चेत् पिता वदति अहमेव प्राप्तवान् इति। किं जातमस्ति? प्रथमं पुत्रे स्वामित्वम् आरोपितम् अस्ति, ततः अनन्तरं पुत्रस्य साकल्यं स्वस्मिन् आरोपितम्। तथा च स्वामित्व अध्यास पुरस्करं पुत्रधर्माः अपि आत्मनि आरोप्यन्ते। एवं रूपेण आत्मनि अनात्मनाम् अनात्मधर्माणां च अध्यासः भवति। प्रायः मया सर्वांशेन निरूपितम् इति प्रतीयते। इतः परं पङ्क्तयः योजनीयाः सन्ति। पङ्क्तियोजनं करोमि। तत्र तत् तत् इति बहुत्र कथनं क्रियते, तस्य अर्थम् अहं कथयन् गच्छामि। तदनुसारेण भवन्तः अपि योजनं कुर्वन्तु। तेन अज्ञान अध्यास विशिष्ट चैतन्ये अहंकाराध्यासः, अहंकाराध्यासः इत्यनेन अंतःकरणाध्यासः इति अर्थः विवक्षितः अस्ति। तद्विशिष्टे कामसंकल्पादीनाम् अहंकारधर्माणाम् इन्द्रियधर्माणां च काणत्व बधिरत्व क्लीबत्वादीनाम् अध्यासः तद्विशिष्टे नाम मनोविशिष्टे इति अर्थः। मनोविशिष्टे केषाम् अध्यासः? कामसंकल्पादीनाम् अहंकारधर्माणाम्। अहंकारधर्माः एते अथवा अंतःकरणधर्माः इति मया कदाचित् कथितमस्ति, क्लेशो नास्ति। अहंकारधर्माणां कामसंकल्पादीनाम् अध्यासः, ततः अनन्तरम् इन्द्रियधर्माणां च काणत्व बधिरत्व क्लीबत्वादीनाम् अध्यासः, इन्द्रियधर्माणां च अध्यासः भवति। इदानीं प्रश्नः, इन्द्रियाणाम् अध्यासः किमर्थं न उक्तः? उच्यते इन्द्रियाणां तु
परोक्षत्वात् न अपरोक्षधर्म्यध्यासः इति सिद्धान्तः। अपरोक्षे धर्मिणि अध्यासः न इन्द्रियाणाम् इति सिद्धान्तः। एवं सिद्धान्तः स्वीकृतः अस्ति। किमर्थम् इति टीकास्थः विचारः। तद्विशिष्टे च दर्शित सूक्ष्म अध्यास विशिष्टे इति अर्थः। तद्विशिष्टे च स्थूल देहाध्यासः धर्म पुरस्कारेण एव अहं मनुष्यः इत्याद्याकारः। मनुष्यत्वादि धर्मपूर्वकं धर्म विशिष्ट रूपेण एव देहस्य अध्यासः भवति इति अर्थः। पुरस्कारेण एव अहं मनुष्यः इत्याद्याकारः। आकारम् अपि प्रदर्शयन्ति अहं मनुष्यः इत्याद्याकारः। न तु स्वरूपतः अहं देहः इति अध्यासः। देहस्य देहत्वेन रूपेण अध्यासो नास्ति। रजतं रजतरूपेण एव अथवा रजतत्वेन रूपेण शुक्तिकायाम् अथवा इदमि आरोपितम्। परन्तु देहः देहत्वेन रूपेण न आरोपितः, मनुष्यत्वादि धर्म विशिष्ट रूपेण आरोपितः। अतः अहं मनुष्यः इत्येव अनुभवः। अहं मनुष्यः अहं देहः इति अनुभवो नास्ति। न तु स्वरूपतः अहं देहः इति अध्यासः तथा प्रतीत्यभावात् अहं देहः इति प्रतीतेः अभावात् इति अर्थः। तद्विशिष्टे च अग्रे तद्विशिष्टे च इत्युक्ते स्थूल देहाध्यास विशिष्टे इति अर्थः। स्थूल देहाध्यास विशिष्टे च स्थौल्यादीनां देहधर्माणाम् अध्यासः। सम्यक्। तद्विशिष्टे च भाष्यानां पुत्र भार्यादीनां साकल्य वैकल्यादि धर्माध्यासः। अत्र इदम् अवगन्तव्यमस्ति। स्वामित्व पुरस्कारेण साकल्य वैकल्यादिकम् अध्यस्यते इति। प्रथमं स्वामित्वम् आरोपणीयमस्ति, ततः अनन्तरमेव साकल्य वैकल्यादिकम् आरोपयितुं शक्यते इति स्थितिः। कश्चित् वर्तते, सः स्वपुत्र विषये एवं न चिन्तयति अहम् एतस्य स्वामी इति न चिन्तयति। तद्दशायां पुत्रः सकलः वा भवतु, तदानीं पितुः किमपि न गच्छति अथवा आनन्दादिकं न अनुभूयते पित्रा। अतः स्वामित्व पुरस्कारेण एव अध्यासः इति वक्तव्यं। टीकाकाराः तत् स्पष्टम् उक्तवन्तः सन्ति। अतः स्वामित्व पुरस्कारेण एव साकल्यादीनां देहधर्माणाम् अध्यासः इति वक्तव्यं। तद्विशिष्टे च भाष्यानां पुत्रभार्यादीनां साकल्य वैकल्यादि धर्माध्यासः। इदानीम् एतावता आत्मनि अनात्मनः अध्यासः अनात्मधर्माणां च अध्यासः उक्तः। इतः परम् अनात्मनि आत्मनः अध्यासः उच्यते। पश्यन्तु, एवं चैतन्यस्य अपि अहंकारादिषु देहपर्यन्तेषु अध्यासः संसर्गतः। सावधानतया श्रोतव्यमस्ति, अन्यथा समन्वये क्लेशः भवति। पूर्वं प्रश्नः कश्चन पृष्टः आसीत्, आत्मनि अनात्मनः अध्यासो वा अथवा विपरीततया अध्यासो वा इति। उभयथापि न भवति इति निरूपणं च कृतमासीत्। इदानीम् अस्माभिः उच्यते प्रथमम् आत्मनि अनात्मनः अध्यासः भवत्येव इति। तत्तु उक्तमेव, क्षम्यताम्, उक्तमेव। इतः परम् अनात्मनि आरोपः भवति इति उच्यते। साक्षात् प्रश्नः आगच्छति, भोः आत्मा सत्यः खलु? सत्यः आत्मा अनात्मनि कथम् आरोप्यते इति। तदानीम् उच्यते स्वरूपेण न आरोप्यते किन्तु संसर्गतः आरोप्यते इति। यथा दर्पणे मुख संबंधः एव आरोपितः आसीत्, एवमेव अनात्मनि चैतन्य संबंधः आरोप्यते। अनात्मनि वस्तुतः चैतन्यं नास्ति, परन्तु चैतन्य संबंधः आरोप्यते इति। इदम् अन्यत्र स्थले प्रथमं प्रदर्शयामि। अध्यासः
यत्र निरूप्यते तत्र वेदांत आचार्यैः कश्चित् नियमः उच्यते। नियमः एवमस्ति, संक्षेप शारीरक आचार्याणां वचनम् अध्यस्तमेव हि स्फुरति भ्रमेषु इति। यत् अध्यस्तं तदेव भ्रमे विषयः भवति, यत् अध्यस्तं न तत् भ्रमे विषयो न इति अभिप्रायः। इदं रजतम् इति स्थलम् आदाय पर्यालोचयामः। इदं रजतम् इति स्थलं, तत्र पुरतः शुक्तिका अस्ति, परन्तु शुक्तिका शुक्तित्वेन रूपेण न ज्ञायते। किमर्थं न ज्ञायते इत्युक्ते शुक्तिः कुत्रचित् आरोपिता न अनध्यस्ता एव अस्ति। अतः शुक्तिः अस्माभिः नैव अवगम्यते। झटिति प्रश्नः आगच्छति, अस्तु भोः, इदमि कथंचित् रजतस्य आरोपः जातः अस्ति, अतः रजतम् अवगम्यते इति तु सम्यक्, परन्तु इदमः कुत्रचित् आरोपः नास्ति खलु। इदमः कुत्रचित् आरोपः नास्ति चेदपि इदमः प्रतीतिः जायमाना अस्ति, तथा च अध्यस्तम् एव स्फुरति इति कथम् इति तत्र उच्यते। इदमः अपि रजते आरोपः अस्ति। इदं रजतम् इति प्रतीतिः अस्ति, रजतम् इदम् इति च प्रतीतिः अस्ति। तथा च रजते इदमः आरोपः जायते इति अवश्यं वक्तव्यम्। इदानीं पुनः प्रश्नः आगच्छति, भोः, इदमंशः तु सत्यः खलु, सत्यः यः अंशः सः कथम् आरोप्यते इति। तत्र उच्यते, रजतं यथा स्वरूपेण इदमि आरोपितं वर्तते, तद्वत् स्वरूपेण इदमः रजते आरोपः न, किन्तु रजत संबंधः एव आरोप्यते, रजत संसर्गः एव आरोप्यते। इदं भाषा शास्त्रीय भाषया द्विधा कथ्यते। एकं तु संसर्ग विशिष्ट रूपेण इदमः रजते आरोपः इति। संसर्ग विशिष्ट रूपेण इदमः रजते आरोपः, अथवा रजते इदं आरोप्यते संसर्गतः इति कथ्यते। संसर्ग विशिष्ट रूपेण इदमः आरोपः इति कथ्यताम्, अथवा इदं संसर्गतः आरोप्यते इति वा कथ्यतां, क्लेशो नास्ति। एवमेव प्रकृते अपि अहं जानामि, अहं गच्छामि इत्यादिषु अनुभवेषु आत्मा अपि विषयीक्रियते। आत्मा यदि विषयीक्रियते तर्हि सोऽपि अध्यस्तः इति वक्तव्यम्। सोऽपि सः यदि न अध्यस्तः तर्हि शुक्तिका यथा नैव ज्ञायते तत्स्थले, तद्वत् अत्रापि आत्मनः भानं न स्यात्। अतः आत्मनः अपि अध्यासः वक्तव्यः। आत्मनः स्वरूपेण अध्यासो वा न, स्वरूपेण अध्यासः न, आत्मनः केवलम् अध्यस्यते। तथा च चैतन्यस्य संसर्ग विशिष्ट रूपेण अध्यासः इति अंशः सिद्ध्यति। इदमेव वक्तव्यं चेत् अंतःकरणे चैतन्य संबंधः अध्यस्यते इति वक्तुं शक्यते, अथवा अंतःकरणे संसर्ग विशिष्ट रूपेण चैतन्यस्य अध्यासो भवति इति वक्तुं शक्यते। विषयः ईषत् क्लिष्टः अस्ति इति सम्यक्, परन्तु इदम् अवधेयमेव अस्ति इति कृत्वा सम्यक् निरूपणं क्रियमाणम् अस्ति। यदि एतावत् न अवगन्तुं शक्नुवन्ति तर्हि एतावत् एव अवगच्छन्तु। यथा दर्पणे मुखसम्बन्धः आरोप्यते, एवमेव अंतःकरणे चैतन्य संबंधः आरोप्यते। एतावदेव अवगच्छन्तु सद्यः। ये तु शास्त्रे प्रवेशं प्राप्तवन्तः ते तु इमम् अंशम् अवगन्तुं शक्नुवन्ति। चैतन्य संबंधः आरोप्यते अंतःकरणे इति कथ्यते, तदानीमपि अवगन्तुं शक्नुवन्ति। संसर्ग विशिष्ट रूपेण चैतन्यस्य अध्यासो भवति, इदमपि अवगन्तुं शक्नुवन्ति। अतः क्लेशो नास्ति। इदानीं पङ्क्तिम् अहं पठामि, पश्यन्तु।
एवं चैतन्यस्य अपि अहंकारादिषु देहपर्यन्तेषु अध्यासः संसर्गतः संसर्गतः अध्यासो भवति। इतः परम् अध्यास व्यवधान तारतम्याच्च प्रेम तारतम्यम् एकः प्रश्नः आगच्छति। यदि सर्वम् आत्मनि एव आरोपितम् अस्ति तर्हि प्रेम्णि प्रेम इत्यनेन स्नेहभावः विवक्षितः अस्ति प्रेम्णि तारतम्यं कथम् अनुभूयते इति उत्कट अनुत्कटत्वं कथम् अनुभूयते इति प्रश्नः। कः अभिप्रायः इत्युक्ते पुत्रः गच्छति कुत्रचित् अस्ति एकस्मिन् भवने पुत्रः अस्ति अहमपि अस्मि इति स्थितिः अग्निज्वालनादिकं जातं तदानीं पुत्रं परित्यज्यापि अहं बहिः गच्छामि इति लोके अनुभूयते। दृष्टान्तः सम्यक् न निरूपितः क्षम्यतां। कश्चित् वर्तते पिता सः पुत्रेण सह वर्तते अग्निः तत्र भवने पतितः तद्दशायां पुत्रं परित्यज्य एव पिता ततः गच्छति इति। अत्र किं जातम् इत्युक्ते पुत्रः अपि आरोपितः अस्ति शरीरम् अपि आरोपितम् अस्ति। शरीरे प्रेम अधिकम् अस्ति पुत्रे प्रेम न्यूनम् अस्ति इति दृष्टं। तथा च पुत्रे न्यूनं प्रेम स्वशरीरे अधिकं प्रेम इत्येतत् कथम् इति प्रश्नः। सर्वमपि आत्मनि एव आरोपितं खलु तर्हि तरतमभावः कथं भवितुमर्हति इति प्रश्नकर्तुः आशयः। तत्र समाधानम् इदमस्ति अध्यास व्यवधान तारतम्येन प्रेम तारतम्यम् इति। कश्चित् अस्माकं परिचितः अस्ति सः यदि किञ्चित् कथयति तर्हि अस्माकम् अधिकं दुःखं भवति यतः तस्मिन् अस्माकम् आरोपः अस्ति। यः तावत् किञ्चित् दूरे अस्ति नाम अत्यन्तम् आरोपः नास्ति सः किञ्चित् कथयति चेत् तदानीम् अत्यन्तं दुःखं न भवति ईषदेव दुःखं भवति। किमर्थम् एवम् इत्युक्ते यः मत्सम्बन्धी वर्तते तद्विषये अस्माकम् अध्यासः अधिकः वर्तते। यः तावत् दूरे अस्ति तद्विषये तु अध्यासः अल्पः अस्ति। एवं यत्र तावत् व्यवधानम् अधिकं भवति तत्र प्रेम अल्पं भवति। यत्र तु व्यवधानम् अल्पम् अस्ति तत्र प्रेम्णि अपि आधिक्यं भवति। तदेव अत्र कथयन्ति अध्यास तारतम्याच्च प्रेम तारतम्यं तदुक्तं वार्तिकामृते। वार्तिककाराः वदन्ति किं वित्तात् पुत्रः प्रियः पुत्रात् पिण्डः पिण्डात् तथेन्द्रियम् इन्द्रियेभ्यः प्रियः प्राणः प्राणादात्मा परः प्रियः इति। इदानीम् अर्थं तु अवगन्तुं शक्नुमः। वित्तात् पुत्रः प्रियः वित्तं दत्वापि पुत्रस्य रक्षणं कुर्वन्ति इति लोके दृष्टमस्ति। वित्तात् पुत्रः प्रियः पुत्रात् पिण्डः पुत्र अपेक्षया पिण्डः पिण्डः नाम स्थूलशरीरं पिण्डः प्रियः पिण्डात् अपि इन्द्रियं प्रियम् इन्द्रियेभ्यः अपि प्राणः प्रियः प्राणापेक्षया परः प्रियः भवति आत्मा। इतः परम् अपेक्षितम् अंशं ग्रन्थकाराः स्वयमेव पूरयन्ति। पिण्डः स्थूलशरीरं पिण्डः इति पदेन विवक्षितं। प्राणः अन्तःकरणं प्राणः इति पदेन अन्तःकरणं विवक्षितम्। इतः परं कश्चन प्रश्नः देहापेक्षया इन्द्रिये स्नेहभावः अधिकः अस्ति इति कथम् अवगम्यते इति। समाधानं सुलभमस्ति। युद्धं चलति युद्धकाले शस्त्रपातः जायमानः अस्ति। तत्काले चक्षुषः पुरतः एकं शस्त्रम् आगच्छदस्ति। तत्काले वयं हस्तं वा अग्रे नयामः चक्षुषः निमीलनं वा कुर्मः। एवं केनचित् प्रकारेण वयं चक्षुषः रक्षणं कुर्मः। अनेन किम् अवगम्यते चक्षुषि प्रेम अधिकं वर्तते अतः स्वशरीरं दत्वा वा वयं शरीरं पुरतः संस्थाप्य वा वयं
इन्द्रियस्य रक्षणं कुर्मः इति स्थितिः। अग्रे प्रश्नः इन्द्रियापेक्षया प्राणः अथवा अन्तःकरणं कथं प्रियम् इति। तत्र सर्वाणि इन्द्रियाणि निष्क्रियाणि जातानि इति चिन्तयन्तु। तदवस्थायामपि कश्चित् जीवितुम् इच्छति, तस्य अन्तःकरणं भवति, तद्बलादेव सः जीवितुम् इच्छति। यदि इन्द्रियापेक्षया मनसि प्रेम अधिकं नैव स्यात् तर्हि तदानीं सः शरीरं त्यजेदेव, न त्यजति। प्राण यावत् पर्यन्तं क्षम्यताम् इन्द्रिये शक्तिः नास्ति, इन्द्रियाणि कार्यं नैव कुर्वन्ति इति एतस्यां स्थितौ अपि मनसि प्रेम अस्ति इति कृत्वा सः अवश्यं तिष्ठति एव। तथा च इन्द्रियाणाम् अपेक्षया प्राणेषु नाम अंतःकरणे प्रेमः अधिकं वर्तते। तदेव उक्तं प्राणः अंतःकरणं। मया कदाचित् प्राणाः इति पदप्रयोगः कृतः, प्राणः इति एव विवक्षितमस्ति। प्राणः अंतःकरणं। देहापेक्षया च इन्द्रियाणां प्रियत्वं शस्त्रवृष्ट्यादिधारापाते चक्षुरादीनां मीलनदर्शनात् अनुभवसिद्धम्। तथा च अयमध्यासः कीदृशः इत्युक्ते निरूप्यते तेन अन्योन्याध्यासात् परस्परम् आत्मानात्मनोः अध्यासात् चिदचित् ग्रन्थिरूपः अध्यासः। चिदचित् ग्रन्थिरूपः नाम परस्पर संबन्धरूपः। चित् आत्मा अचित् अनात्मा, अनयोः परस्पर संबन्धरूपः एव अयम् अध्यासः। बहुत्र शास्त्रे शास्त्रगोष्ठ्यादिषु प्रयोगः क्रियते चिदचित् ग्रन्थिः अध्यासः इति। चित् नाम आत्मा, अचित् नाम अनात्मा, एतयोः परस्पर तादात्म्य संबन्धरूपः एव अध्यासः इति अर्थः विवक्षितः। इदानीं प्रश्नः उभयोः अपि क्षम्यतां, प्रश्नः अन्यः क्रियते, परस्परम् अध्यासः कुतः अभ्युपगम्यते इति। एतस्य समाधानं मया पूर्वमेव उक्तमस्ति, ग्रन्थकाराः इदानीं कथयन्ति। परस्परम् अध्यासः कुतः अभ्युपगम्यते, अन्योन्याध्यासः कुतः अभ्युपगम्यते इति समाधानं ग्रन्थकाराः लिखन्ति। एकतरस्य अध्यासाङ्गीकारे अन्यतरस्य अभानप्रसङ्गात् एकम् आत्मा तस्मिन् अनात्मनः अध्यासः जातः चेत् आत्मनः प्रतीतिः भवितुं नार्हति। विपरीतरूपेण जातः चेत् अध्यासः तदानीम् अनात्मनः प्रतीतिः भवितुं नार्हति। तथा च उभयोः प्रतीतिनिरूपणार्थम् अवश्यं परस्पराध्यासः वक्तव्यः। अत्र स्थलं सम्यक् स्मर्तव्यम् अस्ति। शुक्तिरजतस्थलं, शुक्तिरजतस्थले शुक्तिः तावत् न अध्यस्ता अस्ति। शुक्तिः न अध्यस्ता अस्ति इति कृत्वा शुक्तिः भ्रमे न विषयीक्रियते। इदं संक्षेपशारीरके सम्यक् लिखितमस्ति। न्यायरत्नावल्यां श्लोकः उद्धृतः अस्ति। तं श्लोकम् अहं टीकास्थं पठामि। इदमर्थ वस्तुवपि भवेत् रजते परिकल्पिते रजत वस्तु इदमि रजत भ्रमे अस्य च परिस्फुरणात् नहि खलु शुक्तिरिव इति श्लोकः अस्ति। अस्य तात्पर्यम् इदमस्ति। इदमर्थः अपि रजते आरोपितः, रजतम् अपि इदमर्थे आरोपितम्। रजतं स्वरूपेण इदमर्थे आरोपितं वर्तते, इदमर्थस्तु स्वरूपेण न आरोपितं वर्तते, किन्तु संसर्गतया आरोपितम् अस्ति। यदि इदमर्थः आरोपितः न स्यात् तर्हि इदं रजतम् इति प्रतीतौ इदमः ग्रहणम् एव भवितुं नार्हति स्म। कथमिव शुक्तिकायाः तावत् यथा ग्रहणं न भवति तद्वत् इदमः अपि ग्रहणं न भवति स्म इति अत्र श्लोकस्य आशयः वर्तते। एतावत् पर्यन्तम् अस्माभिः पठनवेलायां किं पठ्यते इत्युक्ते पठितं भवति इत्युक्ते शुक्तिकायाम् अथवा इदमि इति वदामि, इदमि रजतस्य आरोपः इत्येव पठितं भवति। रजते इदमः आरोपः इति पठनं तु प्रायः न कृतं भवति।
किमर्थम् इत्युक्ते तत्र इदं प्रायः कारणं प्राथमिकग्रन्थ पठनवेलायाम् एतस्य अपेक्षा नास्ति इति कृत्वा प्रायः न पाठयन्ति इति एकं कारणं। द्वितीयं कारणम् इदमंशः अध्यस्तः अपि अनध्यस्तः अपि इति वक्तुं शक्यते। इदमंशः यः वर्तते सः स्वरूपेण अनध्यस्तः, अतः एव नेदं रजतम् इत्यत्रापि इदमंशः प्रतीयते। अतः स्वरूपेण तु सः अध्यस्तः न, परन्तु संसर्ग विशिष्टतया तु अध्यस्तः, अन्यथा तस्य प्रतीतिः भवितुं नार्हति स्म। अतः किम् इत्युक्ते स्वरूपेण न अध्यस्तः इति मनसि कृत्वा वयं किं पाठयामः अथवा पठामः इत्युक्ते इदमि रजतस्य आरोपः इति एतावदेव पठामः। इतः परम् अग्रे गच्छामः। तत्र उदाहरणं प्रदर्शयन्ति, क्षम्यतां, किञ्चित् प्रारम्भतः पठामि। एकतरस्य अध्यासाङ्गीकारे अन्यतरस्य अभानप्रसङ्गात् अध्यस्तस्य एव भ्रमे भाननियमात् इमे रङ्गरजते इति समूहालम्बनभ्रमवत् अवश्यम् इतरेतराध्यासः। प्रथमं रजतं स्थापितम् अस्ति, ततः अनन्तरं रङ्गं स्थापितमस्ति। रजतम् इव प्रकाशमानः कश्चन पदार्थः रङ्गम् इत्यनेन विवक्षितः अस्ति। प्रथमं रजतं स्थापितमस्ति, परन्तु तद् रङ्गम् इति गृह्यते। ततः अनन्तरं रङ्गं स्थापितमस्ति, तद् रजतम् इति गृह्यते। कथम् इति प्रक्रियां न्यायमतानुसारेण वदामि। तत्र प्रथमं रजतमस्ति, रजते तावत् रङ्गत्वं नास्ति, तथा च रङ्गत्व अभाववति रजते रङ्गत्व प्रकारकं ज्ञानं जायमानमस्ति, इदं रङ्गम् इति। एवमेव अग्रे रङ्गे तावत् रजतत्वं नास्ति, तथा च रजतत्व अभाववति रङ्गे रजतत्व प्रकारकं ज्ञानं जायमानम् अस्ति। इदं प्रथमं रजतं स्थापितमस्ति, ततः अनन्तरं रङ्गं स्थापितमस्ति इति स्थितिः। एतादृशः यः भ्रमः सः तार्किकभाषायां समूहालम्बनभ्रमः इति कथ्यते। एकं क्षणं। समूहालम्बनभ्रमः इति कथ्यते। तत्र समूहालम्बनभ्रमः यथा तद्वत् अयमपि परस्पर आरोपः इति अनुसन्धेयम्। पश्यन्तु, पङ्क्तिं पठामि। इमे रङ्गरजते इति समूहालम्बनभ्रमवत् इतरेतराध्यासः। इदानीम् आत्मनि अनात्मनः आरोपः जातः, विपरीतरूपेण च आरोपः जातः इति निरूपणं जातं खलु। इदं निरूपणं मनसि स्थापयित्वा प्रश्नं करोति कश्चित्, भोः यदि आत्मनि अनात्मनः आरोपः भवति, विपरीतरूपेण च आरोपः भवति, तर्हि आत्मा अपि आरोपितम्, अनात्मा अपि आत्मा अपि आरोपितः, अनात्मा अपि आरोपितः, आरोपितौ उभौ इति कृत्वा उभयोः अपि मिथ्यात्वम् अस्ति, असत्यत्वम् अस्ति। तर्हि किमवशिष्टं? किमपि न अवशिष्टं। तथा च शून्यवादः आयाति खलु इति। तत्र समाधानम् उच्यते, स्वरूपेण यस्य आरोपः जायते तस्यैव खलु निषेधः क्रियते। नेदं रजतम् इत्यत्र स्वरूपेण किम् आरोपितम् आसीत्? रजतम् आरोपितम् आसीत्, तस्यैव निषेधः क्रियते। इदमंशः तावत् स्वरूपेण नारोपितः, तर्हि किम् आरोपितमासीत्? इदमः संसर्गविधया आरोपः जातः आसीत्। सः संसर्गः मिथ्या भवतु, रजतेन सह इदमः यः सम्बन्धः सः आरोपितः, सः मिथ्या भवतु, क्लेशो नास्ति। इदमः संसर्ग विशिष्टरूपेण आरोपः, सः संसर्गः मिथ्या चेत् मिथ्या भवतु, तावता अस्माकं क्लेशो नास्ति। इदमंशः यः वर्तते सः तु सत्यः, तथैव तिष्ठति। पुनः निरूपणं क्रियते, इदं रजतम् इति स्थले
रजतं तावत् स्वरूपेण आरोपितं, तस्य स्वरूपेण एव निषेधो भवति नेदं रजतम् इत्यत्र। परन्तु इदमः तावत् स्वरूपेण आरोपो नास्ति। केन रूपेण आरोपः? संसर्ग विशिष्ट रूपेण आरोपः। रजत क्षम्यताम्, इदमः संसर्गः आरोपितः अस्ति। सः संसर्गः अवश्यं मिथ्या, सः संसर्गः असत्यः, भवतु क्लेशो नास्ति। तावता इदं तु अवशिष्टमेव, इदमः तु असत्यत्वं नास्ति। तथा च यथा तत्र इदमंशः न बाध्यते, एवमेव प्रकृते अपि संसर्गतः अनात्मनि आत्मनः अध्यासः अभ्युपगतः अस्ति। अतः अनात्म बाध्यतां नाम संबंधः यः वर्तते सोऽपि बाध्यतां नाम, परन्तु आत्मा तु तिष्ठति। अतः आत्मा इति कृत्वा सर्वेषां बाधानन्तरम् अपि आत्मा अस्ति इति कृत्वा शून्यवादः न उत्तिष्ठति। तदेव उक्तं सर्वबाध अवधिभूत चैतन्य परिशेषेण न परिशेषेण च न शून्यवादापत्तिः। अब अध्यासः कीदृशः इति अग्रे कथयन्ति। सत्यानृत संभेदावभासत्वात् अध्यासस्य अयं यः अध्यासः वर्तते सः सत्यानृत संभेदाभ्यासः संभेदावभासः, क्षम्यतां, संभेदः इत्यस्य अभेदः इत्यर्थः। सत्यं चिदात्मा अनृतम् अनात्मा, अनयोः अभेदेन अवभासः एव अध्यासः इति अर्थः। इतः परम् अन्यः प्रश्नः, इदं रजतम् इति स्थलं परिशीलयन्तु। यः आपणे सत्यं रजतं दृष्टवान् अस्ति सः शुक्तिकायां रजतम् आरोपयति अथवा इदमी रजतम् आरोपयति। यस्तु रजतम् आपणादौ सत्यं न दृष्टवान् अस्ति सः तावत् इदमी रजतस्य आरोपं न करोति इति। एवमेव आत्मनि अंतःकरणस्य वा तद्धर्माणाम् आरोपः भवेत् चेत् सत्यदर्शनं कुत्रचित् अपेक्षितम्। आत्मा कर्ता इति प्रमात्मकं ज्ञानं कुत्रचित् अपेक्षितं। तदानीमेव आत्मनि कर्तृत्वादिकम् आरोपयितुं शक्यते। आपणे सत्यरजतं दृष्टम् इदं रजतम् इति, ततः अनन्तरं तस्य रजतस्य आरोपः खलु। एवमेव अहं कर्ता इत्यादि प्रमात्मिका यदि प्रतीतिः कदाचिदस्ति तर्हि आत्मनि कर्तृत्वादिकम् आरोपयितुं शक्यते। तत् नास्त्येव इति कृत्वा कथम् आरोपः इति प्रश्नः। तत्र समाधानम् उच्यते। कश्चित् बालः अस्ति, तं बालम् उपदिशति माता सर्पस्य चित्रं दर्शयित्वा, भोः पुत्र अयं सर्पः अस्ति इति। इदानीं चित्रे विद्यमानः सर्पः वस्तुतः सर्पः न। ततः अनन्तरं सः रज्जुं पश्यति, रज्जुं दृष्ट्वा सर्पम् आरोपयति अयं सर्पः इति। इदानीं रज्ज्वां सर्पम् आरोपयन् अस्ति अयं सर्पः इति। अत्र किं रज्जु क्षम्यतां सर्पविषयकं यथार्थज्ञानं पूर्वम् आसीत् वा इत्युक्ते पूर्वं यथार्थज्ञानं नासीत्, तथापि आरोपं करोति बालः। अनेन किम् अवगम्यते इत्युक्ते यथार्थज्ञानम् आरोपार्थेक्षितम् इति नास्ति, ज्ञानं केवलम् अलम्। सम्यक्। तथा च पूर्वम् अहं कर्ता इति भ्रमात्मकं ज्ञानमस्ति, तेन संस्कारः जायते, तत्संस्कारवशात् पुनः अहं कर्ता इत्यादिकम् आरोप्यते इति भवतु, कोऽपि क्लेशो नास्ति। भवतु एवम् अस्ति चेदपि प्राथमिक अध्यासे का स्थितिः? प्राथमिके अध्यासे प्राथमिके अध्यासे कथम् उपपादनं क्रियते इति प्रश्नः। तदानीम् उच्यते प्राथमिकः अध्यासः इति किञ्चित् नैव अभ्युपगम्यते। अयम् अध्यासः प्रवाहतः बीजाङ्कुरवत् अनादिः अस्ति इति। इतः परं पङ्क्तिं पठामि, पश्यन्तु। तस्मात्
पूर्व अध्यासमूलः कारणकः इत्यर्थः। पूर्व अध्यासमूलः एव अयम् उत्तरोत्तरः अहङ्काराध्यासः बीजाङ्कुरवत् अनादिः। पुनः पठामि। तस्मात् पूर्वाध्यासमूलः एव अयम् उत्तरोत्तराहङ्काराध्यासः बीजाङ्कुरवत् अनादिः। अविद्याध्यासः अपि एवं बीजाङ्कुरवत् अनादिः वा? न, अविद्याध्यासश्च एकः एव अनादि स्वरूपतः अनादिः इति अभिप्रायः। इदानीं स्वरूपतः यदि अविद्या अथवा अज्ञानम् अनादि स्यात् तर्हि भाष्यपङ्क्तिविरोधः भवति। भाष्यकारैः अध्यासस्वरूपं निरूप्यमाणम् आसीत्, अध्यासभाष्ये विचारः क्रियमाणः आसीत्। तद्वेलायाम् अध्यासस्य लक्षणं किम् इति प्रणीतम्। किम् अध्यासस्य लक्षणं प्रणीतमस्ति? स्मृतिरूपः परत्र पूर्वदृष्टावभासः अध्यासः इति। परत्र पूर्वदृष्टावभासः